तदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो चैर्गोखाय क्रन्दते पतीनां पतये नमो नमः कृष्णाय तया धावति सत्त्वानां पतये नमो नमः सहमानाय व्याधिनां व्याधिनीनां पतये नमो नमो निखङ्गिणे कगुहास्तेनानां पतये नमो नमो निचेरवे परिचराय अरण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणै बुद्धिमते तस्कराणां पतये नमो नमः शृगाय वियोजिकाकुशद्भ्यो पतये नमो नमो शिवद्भ्यो नक्तञ्चद्भ्यो विकृन्तानां पतये नमः नमः उष्णीकिणे गिरिचराय कुलुञ्चानां पतये नमो नमः युग्मद्भ्यो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्चवो नमो नमः आयसद्भ्यो सद्भ्यश्चवो नमो नमो विचरितभ्यो विदिद्भ्यश्चवो नमो नमः स्वभ्यो जाग्रतश्चवो नमो नमः शयानेभ्य आसीनेभ्यश्चवो नमो नमः तिष्ठद्भ्यो धावदिशवो नमो नमः सभाभ्यः सभापतिभ्यश्चवो नमो नमो स्वेभ्यो सवदिभ्यश्चवो नमो नमः आप्यादिनेभ्यो विविद्यन्तिभ्यश्चवो नमो नमः उगणाविसृगोहतिभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्चवो नमो युतेभ्यो गणपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभ्यश्चवो नमो नमो रथभ्यो रथेभ्यश्चवो नमो नमः चतुर्भ्यः सङ्ग्रहेतृभ्यश्चवो नमो नमो माद्भ्योर्वकेभ्यश्चवो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमो निघातेभ्यः पुण्यष्टेभ्यश्चवो नमो नमः स्वर्भ्यो मृगभ्यश्चवो नमो नमः श्रियः शवदिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च पृथकेशाय च नमः सहस्राक्षाय च सुधन्वने च नमो गिरिशयाय शिविष्टाय च नमो वीरिष्टमाय च घुमते च नमो अर्थवाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वरदाय च वरदे च नमो ज्ञाय च प्रथमाय च नमः सवे च अजिराय च नमः श्रीभ्याय च श्रीभ्याय च नमः ऊर्म्याय च वसन्याय च नमो राधेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो पर्यवाय च बलवाय च नमो जगन्नाय च जगन्नाय च नमः सौभ्याय च प्रतिशाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च पदान्याय च नमो वर्जाय च कल्याय च नमो वन्याय च कक्षाय च नमः द्रवाय च भद्रवाय च नमः शुभेराय च सुताय च नमः शूराय च भवेदिने च नमो विल्मिने च कवचिने च नमो बर्मिणे च परुधिने च नमः सुताय सेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो ऋषभाय च प्रमचाय च नमो निखङ्गिने च कुदिमते च नमः तीक्ष्णे कवेशाय च नमः स्वाय दासधन्वने च नमः हस्त्याय च पत्याय च नमः काट्याय च निभ्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः गोप्याय च पट्याय च नमो वीत्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ग्याय च वर्ग्याय च नमो वात्याय च ऋग्म्याय च नमो वासव्याय च वासुवाय च महासोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्करे च पशुपतये च नमो ग्रहीवाय च नमो ग्रीवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः सीत्याय च कुल्याय च नमः सख्याय च वेन्याय च नमः सिगत्याय च प्रवाहजाय च नमः किगुंशिलाय च चरणाय च नमः कवर्दिने च पुलस्ताय च नमः अरण्याय च प्रभृत्याय च नमः ऊर्जाय च गोष्ठ्याय च नमः कल्प्याय च केशाय च नमः वर्धस्याय च विवेक्याय च नमः काट्याय च कपरेशाय नमः सत्याय च हत्याय च नमः भागुस्व्याय च रस्याय च नमो लोभ्याय च लोभ्याय च नमो ओभ्याय च सूर्भ्याय च नमः वरणाय च वर्णसताय च नमः उद्गुरमाणाय च विघ्नते च नमः खिदते च प्रखिदते च नमः युगुरुदमृतशवो नमो नमो वागिरिकेभ्यो देवानां गुरुदेभ्यो नमो विष्णुपतिभ्यो नमो विष्णुपतिभ्यो नमः आदिदेभ्यः द्रापेयन्तसर्वदेताचरणीललोहितासां प्रजानां मेघामशूनां माभिर्मारो मोचनाः किञ्चनां ममतायुमारुदाय वीराय प्रभरामहे मतिः यथा समुसगुपते जलगुपते विष्णुं पुष्टं ग्रामे स्मन्यनाथुरं मा जाते रुद्रशिवादरो शिवा स्वाहा वेगति दुर्मतिरघायोः स्थिरामकवसर्पवीटस्तोकायदाय मृडामि कृष्णमशिवतमशिवो नः सुमनाभव परमे वृक्षाय धन्यदाय कृतमुखानाजनविनाकं वृतागहि विकीर्तविलोहित नमस्ते सुभगवाजास्ते तात्रपुहे तयान्योशनिवन्दिताः तात्राणि तात्रतो भावो तव हेतया तासावीशानो